नैवेद्यं पुरतः संस्थाप्य धूपं दीपं च ॐ ब्राह्मणोऽस्य मुखमासीद्बाहो राजन्यः कृतः ऊरु तदस्य जदवैश्यः पद्भ्यां शूद्रो वजायत भगवते ज्ञानेश्वराय नमो नमः। धूपं माघ्रापयामि प्रत्यक्षदीपं सन्दर्शयामि हस्तौ प्रक्षालनं नैवेद्यं निवेदयामि। ॐ मानाभ्या आशीदन्तरिक्षगोशेषणोर्द्यौः शमवर्तता पद्भ्यां ॐ वृषः श्रोत्रां तथा लोकान् कल्पयन् नैवेद्यं समर्पयामि। निवेद्यान्ते आचमनीयं जलं समर्पयामि। प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा मध्ये मध्ये पानीयम् आचमनीयं जलं समर्पयामि। आरार्तिक्यम् ओम इदकुं हविः प्रजननं मे सुदसवीरकुं सर्वगणकुं स्वस्ताय आत्मसनि प्रजा सनि पतु सनि लोक सन्नभयसनि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो वश्मासु दत्ता आरार्ति पार्थिवकुं रजः पितुरप्रायुधामभिः दिवः सदा उद्गृहति आत्मेभाव वर्तते तमः कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्दहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भगवते ज्ञानेश्वराय नमो नमः। आरार्तिक्यं समर्पयामि। जलेन शीतलीकरणं नानागुन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वर चरणकमलेषु मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि। नानम् ॐ घृतं निमिषे घृतामस्य जोर्भृते श्रितो घृतामस्य धाम अनुभवधामा वहमादय स्वाहा कृतं प्रखभवक्षिहव्यं भगवते ज्ञानेश्वराय नमो नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। ॐ मधुपातारितायते मधुशरन्ति सिन्धवः माध्वीर्नः सन्तु मोखधीः मधुरसमुतोखसो मधुमत्पार्थिवगुंरजः मधुदेवरस्तुनः पिता मधुमान्यो वनस्पति मधुमा वसुसूर्यः माध्वीर्गावो भवन्तु नः। भगवते ज्ञानेश्वराय नमो नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि।